वेल्कम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते स्वागतम्। मम नाम चिरावूरि कृष्णानन्दपद्मनाभः। अहं राष्ट्रीयसंस्कृतसंस्थानस्य शृङ्गेरी परिसरे राजीवगान्धी इत्याख्ये व्याकरणप्राध्यापकत्वेन कार्यं करोमि। सम्प्रति वयं परिभाषेन्दुशेखरे अंगवृत्ते पुनर्वृत्ता विधिः, संज्ञापूर्वको विधिः अनित्यः, आगमशास्त्रम् अनित्यं, गणकार्यम् अनित्यं, अनुदात्तेत्वलक्षणम् आत्मनेपदम् अनित्यं, नैघटितम् अनित्यम् एवं आतिदेशकम् अनित्यं, सर्वविधिभ्यो लोपविधिः इड्विधिश्च बलवान् इति परिभाषाः पठामः। अस्मिन् पाठे अंगवृत्ते पुनर्वृत्तावविधिः इति परिभाषायाः ज्ञापकत्वम् एवं युष्मभ्यम् इत्यत्र अनुपपत्तिः कथं वार्यते इति, एवमेव संज्ञापूर्वको विधिरनित्यः इति परिभाषायाः किं ज्ञापकं, तथा तस्याः परिभाषायाः अर्थः कः इति, तथैव तनादिकृञिभ्य उः इति सूत्रे कृञिग्रहणं किं प्रयोजनकम्, अनन्तरं तेन का परिभाषा ज्ञाप्यते, गणकार्यमनित्यम् इति परिभाषायाः विवरणम्, अनन्तरं नैघटितमनित्यम् इति परिभाषायाः ज्ञापकम् अनुदात्तं पदमेकवर्ज्यम् इत्यत्र वर्जग्रहणप्रयोजनं बोधयति इति। ततः अत्र परिभाषाः भाष्ये न वर्तन्ते इति एते अंशाः प्राधान्येन विचार्यन्ते। पूर्वस्मिन् पाठे अस्माभिः तन्मध्यपतितस्तद्ग्रहणेन गृह्यते एवं लुग्विकरणालुग्विकरणयोः अलुग्विकरणस्य प्रकृतिग्रहणेन्यधिकस्यापि ग्रहणम् इति तिस्रः परिभाषाः पठिताः। अस्माभिः तिस्रः परिभाषाः पठिताः। तत्र तासां परिभाषाणां प्रयोजनं किम् इति सविस्तरं निरूपितम्। सम्प्रति अत्र पाठे 8 परिभाषाः विचार्यन्ते। तत्र अंगवृत्ते पुनर्वृत्तावविधिः इति परिभाषा, एवं युष्मभ्यम् इत्यत्र एत्वं कथं वार्यते इति, ततश्च एवं इयम् अंगवृत्ते पुनर्वृत्तावविधिः इति परिभाषा लक्ष्यसाधिका न इति च अत्र पाठे विविच्यते। एवं अत्र अविद्यमानाः भाष्ये अविद्यमानाः परिभाषाः 7 प्रतिपादिताः वर्तन्ते। लक्ष्यसाधिकाः इमाः न भवन्ति इति भाष्यतत्त्वविदः वदन्ति। तत्र 7 परिभाषाः भाष्ये न वर्तन्ते। ताः संज्ञापूर्वकविधेरनित्यत्वम्, आगमशास्त्रमनित्यं, गणकार्यमनित्यम्, अनुदात्तेत्वलक्षणम् आत्मनेपदम् अनित्यम्, एवं नैघटितमनित्यम्, आतिदेशकमनित्यं, सर्वविधिभ्यो लोपविधिः इड्विधिश्च बलवान् इति 7। एताः परिभाषाः भाष्ये न वर्तन्ते इति। तर्हि तासां परिभाषाणां का गतिः, तत्परिभाषासाध्यप्रयोजनानां कथं सिद्धिः इत्यादि अग्रे निरूप्यते। प्रथमतः अंगवृत्ते पुनर्वृत्तावविधिः इति परिभाषां पश्यामः। तत्र युष्मद् शब्दात् चतुर्थ्येकवचने भ्यस् प्रत्यये युष्मद् भ्यस् इति स्थिते शेषे लोपः इत्यनेन अन्त्यस्य दकारस्य लोपे भ्यसोभ्यम् इत्यनेन भ्यमादेशे च युष्म भ्यम् इति रूपं सिद्ध्यते। शेषे लोपः इत्यनेन विधीयमानः लोपः अन्त्यलोपः इत्येकः पक्षः
तथा टिलोपः इति अपरः पक्षः वर्तते। एवमेव भ्यसोभ्यम् इत्यत्रापि आदेशः भ्यम् इति एकः पक्षः, एवमेव अभ्यम् इत्यपि आदेशः इति द्वितीयः पक्षः। टिलोपपक्षे युष्म इति शिष्यते, तदा अभ्यम् इति पाठः ग्राह्यः भवति। एवं युष्म अभ्यम् युष्मभ्यम् इति रूपं तस्मिन् पक्षे सिद्ध्यति। अन्त्यलोपः इति पक्षे भ्यमि अभ्यमिव युष्मभ्यम् इत्येव रूपं भवति। यतः अभ्यम् इति छेदे अतो गुणे इत्यनेन पररूपमेकम् अधिकं कर्तव्यम्। एवञ्च युष्म भ्यम् युष्म अभ्यम् इति दशायां युष्मभ्यम् इति रूपं सिद्ध्यते। किन्तु भ्यम् इति छेदः इति पक्षे युष्मभ्यम् इति स्थिते झलादिप्रत्ययः परः अस्ति इति कृत्वा तत्र बहुवचने झल्येत् इत्यनेन एत्वं प्राप्नोति। तदानीम् इयं परिभाषा आरभ्यते अङ्गवृत्ते पुनर्वृत्ता वविधिः इति। अङ्गवृत्ते पुनर्वृत्ता वविधिः इति परिभाषा अङ्गे वृत्तम् अङ्गवृत्तम् इति सप्तमी तत्पुरुषः अत्र आश्रयणीयः भवति। अङ्गपदम् अङ्गाधिकारपरम्, एवञ्च अङ्गाधिकारे यन्निष्पन्नं कार्यं तत्र पुनः कार्यान्तरे प्रवृत्तिः न भवति। अर्थात् अङ्गाधिकारे एकं कार्यं प्रवृत्तं चेत् पुनः अङ्गाधिकारीयं कार्यं न भवति इति परिभाषायाः अर्थः सिद्ध्यते। तथा च प्रकृते अयं दोषः वार्यते। एकस्मिन् अङ्गाधिकारीये कार्ये कृते पुनः द्वितीयं कार्यं न भवति इत्युक्तत्वात् अत्र युष्मभ्यम् इत्यत्र भ्यसोभ्यम् इति अङ्गाधिकारीयं कार्यं कृतम्, अतः ततः परं पुनः अङ्गाधिकारीयं कार्यं बहुवचने झल्येत् इति एतुरूपं न भवति। तथा च युष्मभ्यम् इति इष्टं रूपं सिद्ध्यते। अत्र परिभाषायाः ज्ञापकं भवति ज्यादादीयसः इत्यत्र आद्विधानं। तथा हि अयमनयोः प्रशस्तः इत्यर्थे प्रशस्यशब्दात् द्विवचनविभज्योपपदे तरवीयसनौ इत्यनेन ईयसन् प्रत्ययः। तथा च प्रशस्य ईयस् इति स्थिते ज्यच इत्यनेन प्रकृतेः प्रशस्यशब्दस्य ज्यादेशः भवति। ज्यादेशस्य अनेकाल्त्वात् सर्वादेशः अयं भवति। तथा च ज्य ईयस् इति स्थिते ज्यादादीयसः इति सूत्रेण ईकारस्य स्थाने आकारः आदेशः विधीयते। अत्र ज्यात् इति पञ्चम्या ज्य इत्यस्मात् परस्य ईयसन् इत्यत्र आदेः परस्य इत्यनेन आदेः ईकारस्य आकारादेशः भवति। तथा च ज्य आयस् इति स्थिते सवर्णदीर्घे स्वादिकार्येषु च कृतेषु ज्यायान् इति रूपं भवति। किन्तु ज्यादादीयसः इति सूत्रेण आकारविधानं प्रकृते मास्तु, यतः बहोर्लोपो भूच बहोः इति सूत्रात् लोपः इत्यस्य अनुवृत्तिः भवति। तथा च तदनुवृत्तिं स्वीकृत्य जाद्यः परस्य ईकारस्य लोपः एव साक्षात् भवतु। तेन ज्य यस् इति स्थिते अकृत्सार्वधातुकयोर्दीर्घः इत्यनेन दीर्घेणैव ज्यायान् इति रूपं सिद्ध्यति खलु। तथा च ज्यायान् इति रूपे सिद्धे आद्विधानं व्यर्थीभूय इमां परिभाषां ज्ञापयति। ज्ञापितायां तु बहोर्लोपो भूच बहोः इति अङ्गाधिकारीयं कार्यं वर्तते। तच्च सूत्रं षष्ठाध्याये चतुर्थपादस्य 850
एकशतन्तमं सूत्रम्। एवम् अकृत्सार्वधातुकयोः इत्यनेन दीर्घः पुनः न भवति, तदपि अङ्गाधिकारे वर्तते। अतः आद्विधानं स्वांशे चरितार्थं भवति। यतः एकस्मिन् अङ्गाधिकारीये कार्ये कृते द्वितीयम् अङ्गाधिकारीयम् अकृत्सार्वधातुकयोर्दीर्घः इति दीर्घरूपं कार्यं कर्तुम् अत्र न शक्यम् इति। किञ्च अत्रायं विशेषः वर्तते, अनेन ज्ञापकेन भिन्नस्थानिकविषयेपि एषा परिभाषा प्रवर्तते इति। यतोहि लोपः ईकारस्य वर्तते, एवं दीर्घः अङ्गस्य अकारस्य इति भिन्नस्थानिकत्वं वर्तते। ज्ञाजनोर्जा इति ज्ञापकात् समानस्थानिकत्वे एव प्रवर्तते इति तथा च प्रवर्तते। अपि च इयं परिभाषा अनित्या वर्तते, यतोहि द्वयोः इति निर्देशात्। द्विशब्दात् षष्ठी बहुवचने ओस् प्रत्यये द्वि ओस् इति स्थिते त्यदाद्यत्वे पररूपत्वे च द्वा ओस् इति जाते ओसि च इत्यनेन एत्वे अयादेशे च द्वयोस् इति जाते ऋत्वे विसर्गे च द्वयोः इति रूपम्। अत्र त्यदादीनाम् अह इत्यनेन अत्वम् अङ्गाधिकारीयं कार्यं। तदनन्तरं पुनः अन्यस्य अङ्गकार्यस्य ओसि च इत्यस्य प्रवृत्तिः न भवति। न भवति चेत् तर्हि द्वयोः इति निर्देशः न सङ्गच्छेत। तथा च द्वयोः इति निर्देशेन इयं परिभाषा अनित्या इति ज्ञाप्यते। ज्ञापितायां तु एकस्मिन् अङ्गाधिकारीये कार्ये त्यदादीनामः इति अत्वरूपे कार्ये कृतेपि द्वितीयम् अङ्गाधिकारीयं कार्यम् ओसि च इति एत्वमपि प्रवर्तते। तथा च द्वयोः इति रूपं सिद्ध्यति। तथा च तद् निर्देशस्य स्वांशे चारितार्थ्यमपि सम्भवति। प्राचीनाः सिरदेवादयः अस्याः परिभाषायाः आनुपूर्वीम् अन्येन रूपेण पठन्ति। अङ्गवृत्ते पुनरुवृत्तावविधिः निष्ठितस्य इति परिभाषायाः स्वरूपम् इति ते अभिप्रयन्ति। निष्ठितस्य नाम परिनिष्ठितस्य इत्यर्थः। परिनिष्ठितस्य रूपस्य सिद्धेः अनन्तरम् अङ्गाधिकारीये कार्ये कृते पुनः अङ्गकार्यं न प्रवर्तते इति तेषाम् आशयः। युष्मभ्यम् इत्यत्र एत्वरूपं कार्यं विना परिनिष्ठितत्वम् अस्ति। अर्थात् परिनिष्ठिते रूपे युष्मभ्यम् इत्येव स्वरूपं वर्तते। तथा च अङ्गाधिकारीये कार्ये कृते अर्थात् एत्वरूपे कार्ये कृते युष्मेभ्यम् इति स्यात्। अतः अत्र परिनिष्ठितस्वरूपप्राप्तेः अनन्तरम् अङ्गाधिकारीयस्य एत्वरूपस्य कार्यस्य प्रवृत्तिः न भवति इति तेषाम् आशयः। अतः परिभाषायाः अयं विषयः न भवति। एवञ्च कुतः अनित्यत्वं? प्रकृते युष्मभ्यम् इत्यत्र तेषां मते अङ्गवृत्ते पुनरुवृत्तावविधिः इति परिभाषायाः विषयता एव न भवति। एवञ्च अनित्यत्वेन वारणं कुतः इति चेत् सः पक्षः यः सिरदेवादिभिः उक्तः अङ्गवृत्ते पुनरुवृत्तावविधिः निष्ठितस्य इति आनुपूर्वी भवति इति तं पाठं ग्रन्थकारः सम्यक् नानुमन्यते। सम्यक् समीचीनः पाठः इति नानुमन्यते। निष्ठितस्य इत्यंशः ज्ञाप्यांशे कथं प्रविशति? अस्याः ज्ञापकत्वप्रतिपादकयोः ज्यादादीयसः ज्ञाजनोर्जा इति द्वयोः सूत्रयोः प्रवृत्तिः परिनिष्ठितात् शब्दस्वरूपात् पूर्वमेव दृष्टा। तर्हि ज्ञापकपर साजात्यात् अत्र
परिनिष्ठितस्य इत्यंशः ज्ञाप्यांशे न प्रविशति। अतः ग्रन्थकारः एवं वदति, अनित्यत्वबललभ्यमर्थमादायैव भ्यसोभ्यम् इति सूत्रे भाष्ये निष्ठितस्य इति पठितम् इति। यद्यपि इदं वचनं भाष्यकारैः पठितं, किन्तु तत्र परिभाषायाः अनित्यत्वेनैव तत् फलतया भाष्यकारैः निष्ठितस्य इति पठितं। किञ्च निष्ठितत्वम् इत्यादि केन ज्ञायते? लक्षणैकचक्षुष्केण न ज्ञायते, लक्ष्यैकचक्षुष्कैः तद् ज्ञायते। अतः ज्ञाप्यांशे अयं विषयः न प्रविशति इति। किञ्च अनया परिभाषया लक्ष्यसिद्धिरूपप्रयोजनं किमपि न उक्तं भाष्यकारैः। अर्थात् न किञ्चित् लक्ष्यं भाष्यकारैः अनया परिभाषया साधितम्। अत एव ज्ञाजनोर्जा ज्यादादीयसः इति सूत्रयोः एतां परिभाषां ज्ञापयित्वा किं प्रयोजनम् इत्युक्त्वा पिबतेः गुणप्रतिषेधः उक्तः, सः न वक्तव्यः इत्येव प्रयोजनम् उक्तम्। पा इत्यस्मात् धातोः लटि कर्तरि शपि पिबादेशे सः पिबादेशः यदा हलन्तः भवति तदानीं लघुबुधगुणः प्राप्नोति। तदा अनया परिभाषया अङ्गकार्यस्य पिबादेशरूपस्य कार्यस्य प्रवृत्तेः परं पुनः अङ्गाधिकारीयं कार्यं पुगन्तलघुबुधस्य च इति कार्यं न प्रवर्तते इति। किन्तु एनां परिभाषाम् अन्तरापि आदेशः अदन्तः पिबिरदन्तः इति भाष्यकारैः तत्र प्रयोजनम् उपपादितं वर्तते। तर्हि यदा अयम् अदन्तः आदेशः भवति तदानीं लघुबुधगुणस्य प्राप्तेरेव अभावे पिबतेः गुणप्रतिषेधः उक्तः, स न वक्तव्यो भवति इति प्रयोजनं कथमत्र प्रयोजनतया तिष्ठति इति विचारणीयम्। अतः इदं लक्ष्यसाधकतया इयं परिभाषा लक्ष्यसाधकतया न उपयुक्ता। अनन्यथा सिद्धप्रयोजनं यदि अनया परिभाषया साध्यते चेत् तर्हि तत्प्रयोजनं वक्तुं शक्यते। अपि च भ्यसोभ्यम् इत्यत्रापि अभ्यम् इत्येव छेदः, शेषे लोपः इत्यत्र अन्त्यलोपः इत्येव सिद्धान्तः कृतः। अतः तदपि प्रयोजनम् अन्यथा सिद्धमेव। यथा गुणप्रतिषेधः न वक्तव्यः इति प्रयोजनम् अन्यथा सिद्धं तद्वत्। अतः बहुवचने झल्येदित्यस्य एत्वस्य प्राप्तिरेव नास्ति। तथा च तत्र एत्ववारणार्थम् अस्याः परिभाषायाः उपयोगोऽपि नास्ति। तर्हि ज्ञाजनोर्जा ज्यादादीयसः इति द्वाभ्यां सूत्राभ्याम् इयं परिभाषा ज्ञापिता इति भाष्यकाराणां वचनस्य का गतिः इति चेत् अत्र पिबादेशः अदन्तः इति, एवम् अभ्यम् इत्येव छेदः, शेषे लोपः टिलोपः इति वक्तॄणां भाष्यकाराणाम् अयम् आशयः फलति यत् इयं परिभाषा नास्ति इति। तथा च एकदेशिनः तद्वचनम् इति द्रष्टव्यम्। ज्ञापकता बोधक वचनम् एकदेशिनः इति इतरभाष्यप्रामाण्येन अवगन्तव्यम्। सम्प्रति संज्ञापूर्वको विधिः अनित्यः इति परिभाषां विचारयामः। उवर्णान्तस्य भस्य गुणस्यात् तद्धिते इति ओर्गुणः इति सूत्रस्य अर्थः। उपगोः अपत्यम् इत्यर्थे अण्प्रत्यये औपगवः इति रूपम्। गवां समीपे यः भवति सः उपगुः, उपगोः अपत्यम् इत्यर्थे तस्यापत्यम् इत्यनेन अण्प्रत्ययः। एवञ्च अजादिप्रत्ययः अकारः अण्प्रत्ययः अस्ति इति भसंज्ञा वर्तते यचि भम् इत्यनेन। तर्हि उवर्णान्तस्य भस्य गुणः भवति इति गुणशब्देन गुणः उकारस्य ओकारः
क्रियते। ओकारः साक्षात् पठ्यताम्, यतः उकारस्य गुणः इत्युक्त्वा गुणो नाम कः इति विचारे अदेङ्गुणः इत्यनेन तत्रापि उकारस्य स्थानसाम्यात् ओकारः इति उकारस्य गुणो नाम ओकार एव भवति। तथा च ओरोत् इति सूत्रेणैव ओकारे सिद्धे उकारस्य ओकाररूपप्रयोजने सिद्धे गुणग्रहणं व्यर्थं भवति। तद्व्यर्थीभूय इमां परिभाषां ज्ञापयति संज्ञापूर्वको विधिः अनित्यः इति। संज्ञापूर्वको विधिः अनित्यः इत्यनेन संज्ञापूर्वको विधिः अनित्यः इति परिभाषया अत्र दोषः वार्यते। यतः गुणः इति संज्ञया ओकारः विधीयते, एवञ्च तेन विधीयमानः ओकारः कदाचित् भवेत् कदाचित् न भवेत्, यतः संज्ञापूर्वकतया ओकारस्य विधानात्। अतः संज्ञापूर्वको विधेः अनित्यत्वकथनेन ओदिति पाठे एवं गुणग्रहणं व्यर्थं। व्यर्थीभूय इमां परिभाषां ज्ञापयति संज्ञापूर्वको विधिः अनित्यः इति। तर्हि संज्ञापूर्वकविधेः अनित्यत्वे ओरोत् इति पाठः भवति चेत् सर्वदा उकारान्तस्य भस्य ओकारः एव स्यात्, किन्तु कदाचित् गुणः न स्यात् इति न सिद्ध्यति। अतः संज्ञापूर्वको विधेः अनित्यत्वम् आश्रित्य अग्रे तत् प्रयोजनम् उच्यते स्वायम्भुवम् इति। तथा हि संज्ञापूर्वको विधेः अनित्यत्वम् इति परिभाषायाः स्वरूपं वर्तते। विधेयकोटौ संज्ञापूर्वको विधिः अनित्यः इति परिभाषायाः अर्थः फलति। एवञ्च प्रयोजनं भवति स्वायम्भुवम् इति रूपसिद्धिः। स्वयम्भुवः इदम् इत्यस्मिन् अर्थे तस्येदम् इति सूत्रेण अण् प्रत्ययः। एवञ्च स्वयम्भू आ इति स्थिते अनया परिभाषया गुणः न प्रवर्तते। तथा च अचिष्णुधातु भ्रुवां योर्यङ् इत्यनेन उवङादेशः, उवङः ङित्वात् अन्तादेशः भवति। तथा च अणः णित्वात् आदिवृद्धौ स्वायम्भुव आ स्वायम्भुव विशिष्टात् सुवादिकार्येषु कृतेषु स्वायम्भुवम् इति रूपं सिद्ध्यते। एवं संज्ञापूर्वको विधेः अनित्यत्वाश्रयणेन स्वायम्भुवम् इति रूपं सिद्ध्यते। यदि परिभाषा न स्यात् तर्हि स्वयम्भू आ इत्यवस्थायाम् ओर्गुणः इत्यनेन गुणे स्वायम्भो आ इति जाते एचोयवायावः इत्यनेन अवादेशे स्वायम्भवम् इति रूपं स्यात्। एवञ्च तद्वारणार्थं स्वायम्भुवम् इति रूपसिद्ध्यर्थम् इयं परिभाषा आश्रियते संज्ञापूर्वको विधिः अनित्यः इति। सम्प्रति आगमशास्त्रम् अनित्यम् इति परिभाषां विवेचयामः। आनिलोट् इति सूत्रं, तस्य उपसर्गस्थान्निमित्तात् परस्य लोडादेशस्य आनीत्यस्य नस्य णत्वं भवति इत्यर्थः। प्रभवाणि इति उदाहरणं भवति। प्रपूर्वकात् भूधातोः लोट्लकारे उत्तमपुरुषैकवचने मिप्रत्यये मेर्निः इत्यनेन निभावे न्यादेशे कर्तरिषप् इति शपि गुणः एवं अवादेशः। आडुत्तमस्य पिच्च इत्यनेन आडागमे प्र भव भव आ नि इति जाते सवर्णदीर्घे णत्वे च प्रभवाणि इति रूपम्। नि इत्येव सिद्धे आनिग्रहणं
एतस्याः परिभाषायाः ज्ञापकं भवति। आगमशास्त्रम् अनित्यम् इति। तथा हि आगमशास्त्रम् अनित्यम् इति परिभाषां ज्ञापयते। ज्ञापितायां तु तस्याः प्रयोजनं भवति सागरं तर्तुकामस्य इत्यत्र ईडवभावः। तृतरणप्लवनयोः इति धातोः तुमुन् प्रत्ययः। तुमुन् प्रत्यये तस्य इडागमे च गुणे इटः वृतो वा इत्यनेन दीर्घे तरीतुम् इति रूपम् एवं न भवति इति पक्षे तरितुम् इति रूपं सिद्ध्यते। आगमशास्त्रस्य अनित्यत्वेन प्रकृते इडागमस्य अभावे सति तर्तुम् इत्यपि रूपं भवति इति एतत् परिभाषायाः प्रयोजनम् इति वदन्ति। एवमेव अन्यापि परिभाषा वर्तते गणकार्यमनित्यम् इति। तनादिकृञ्भ्यौः इति सूत्रेण तनादिगणपठितेभ्यः धातुभ्यः एवं कृधातोश्च उप्रत्ययः विधीयते। तनोति इति उदाहरणं। कृधातुः यद्यपि तनादिगणे एव पठितः, अतः तनादित्वादेव उप्रत्ययः तत्र सिद्ध्यति। तथा च कृधातोः पाठः व्यर्थः, व्यर्थीभूय प्रकृतिपरिभाषां ज्ञापयति गणकार्यमनित्यम् इति। तथा च तनादिकृञ्भ्यौः इत्यत्र तनादिगणान् पठितधातु-उद्देश्येन अयम् उप्रत्ययः विधीयमानः अस्ति। अतः इदं कार्यम् उप्रत्ययविधानरूपं कार्यम् अनित्यम् इति कृत्वा कदाचित् सः उप्रत्ययः न स्यात्। तत्र कृधातोः उप्रत्ययं साधयितुं कृधातोः पाठः स्वांशे चरितार्थः भवति। अस्याः परिभाषायाः प्रयोजनं भवति न विश्वसेद् अविश्वस्तम् इत्यत्र विश्वसेद् इति रूपसिद्धिः। श्वसधातुः अदादिगणे पठितः। विश्वसेत् इति रूपम् एवं सिद्ध्यति प्रपूर्वकश्वसधातोः विधिलिङ्लकारे प्रथमपुरुषैकवचने विश्वस् लिङ् इति स्थिते लिङ्गः स्थाने तिबादेशे कर्तरिषभित्यनेन शपि अदादित्वात् लुक् प्राप्नोति, सम्प्रति न क्रियते, अतः अकारः अपि तिष्ठति। तथा च वि श्वस् आ ति इति जाते यासुट् परस्मैपदेषु उदात्तोङ्गिच्च इत्यनेन यासुडागमे, सुट्तिथोः इत्यनेन सुडागमे, लिङ्गस्सलोपोऽनन्त्यस्य इत्यनेन सकारद्वयस्यापि निवृत्तिः, अतो येयः इत्यनेन अतः परस्य या इत्यस्य इयादेशः विहितः। तथा च वि श्वस इय् त इति जाते गुणे यकारस्य लोपोयोर्वलि इत्यनेन लोपे इतश्च इत्यनेन इकारलोपे च विश्वसेत् इति रूपं भवति। अत्र अतो येयः इत्यनेन यः अतः परस्य या इत्यस्य इयादेशः भवति इति यः आदेशः सः अतः परत्वे एव भवति या इत्यस्य स्थाने। तर्हि यदि अयम् अकारः न लुप्यते चेदेव अतः परत्वं सम्भवति। अयम् अकारः कदा न लुप्यते इति चेत् गणकार्यस्य अनित्यत्वे अधिप्रभृतिभ्यः शपः इत्यनेन विधीयमानः यः लुक् सः न भवति इति वक्तव्यं। तथा च अतः परत्वात् या इत्यस्य इयादेशे गुणादिषु विश्वसेद् इति रूपं सिद्ध्यति इति विश्वसेद् इति रूपानुरोधेन इदं प्रयोजनं तिष्ठति इति एतत् परिभाषारब्धॄणाम् आशयः। एवम् अनुदात्तेत्वलक्षणम् आत्मनेपदम् इति परिभाषापि अन्यतमा वर्तते। अत्र चक्षिङ् धातोः अनुबन्धद्वयं वर्तते। ङकारः एकः एवम् इकारः एकः। ङित्वात् अनुदात्तङित आत्मनेपदम् इत्यनेन आत्मनेपदम् आचष्टे इति रूपं। किन्तु द्वितीयः यः इकारः अर्थात् अनुबन्धवर्णः तस्य इत्वं कुतः इति चेत् अनुदात्तेत्वमस्ति इति हेतोः तत्र अनुदात्तेत्वादेव अनुदात्तङित आत्मनेपदम् इत्यनेन आत्मनेपदं सिद्ध्यते। तर्हि ङित्करणं व्यर्थम्।
व्यर्थीभूय इमां परिभाषां ज्ञापयति अनुदात्तेत्वलक्षणम् आत्मनेपदम् अनित्यम् इति। तथा च अनुदात्तेत्वनिमित्तकतया एव आत्मनेपदे सिद्धे ङित्करणं व्यर्थं सत् इमां परिभाषां ज्ञापयति अनुदात्तेत्वलक्षणम् आत्मनेपदम् अनित्यम् इति। तथा च अनुदात्तेत्वलक्षण आत्मनेपदस्य अप्राप्तौ पुनः आत्मनेपदमेव भवतु इत्यर्थं ङित्करणं स्वांशे चरितार्थं भवति। अपि च अत्र प्रयोजनं भवति स्फायन् इति। स्फायी वृद्धौ इत्ययं धातुः अनुदात्तेद्वर्तते। अनुदात्तेद्भवति चेत् आत्मनेपदं भवति स्फायते इति रूपम्। अनुदात्तेद्भवति चेत् ईदृशात् स्फायी धातोः लट्लकारे लटः स्थाने शानच् भवति, तथा च स्फायमानः इति रूपम्। किन्तु स्फायन् इति रूपं कथं सिद्ध्येत् इति चेत् अत्र उच्यते अनया परिभाषया आत्मनेपदस्य अनित्यत्वात् अत्र शानच् न भवति, किन्तु शत्रुप्रत्ययः। यः आत्मनेपदी भवति धातुः तस्मात् परस्य लकारस्य स्थाने शानच् प्रत्ययः, यः धातुः परस्मैपदी भवति तस्मात् परस्य स्थाने लकारस्य स्थाने शत्रुप्रत्ययः भवति इति व्यवस्था। एवञ्च प्रकृते अनुदात्तेत्वलक्षणस्य आत्मनेपदस्य अनित्यत्वात् शानच् न भवति, शत्रुप्रत्ययः। शतरि स्फायन् इति रूपं सिद्ध्यते। अतः स्फायन् इत्यादिरूप सिद्धिरेव प्रयोजनम् इति एतत् परिभाषा अङ्गीकर्तॄणाम् आशयः। नैघटितमनित्यम् इति परिभाषां प्रकृते विवेचयामः। अनुदात्तं पदमेकवर्ज्यम् इति सूत्रं वर्तते। तस्य सूत्रस्य उदात्तो वा स्वरितो वा यत्र विधीयते तमेकं विहाय पदे अन्यत् सर्वम् अनुदात्तं भवति इति अनुदात्तं पदमेकवर्ज्यम् इति सूत्रस्य अर्थः। अत्र अनुदात्तं पदमनेकम् इति सूत्रं क्रियताम्। विनार्थकनया न एकम् अनेकम् इत्यर्थे एकवर्ज्यम् इति लभ्यते। अतः वर्ज्यग्रहणं व्यर्थीभूय नैघटितमनित्यम् इति परिभाषां ज्ञापयते। ज्ञापितायाम् अस्याः परिभाषायाः अर्थः भवति नैघटितशास्त्रबोधितः क्वचित् पर्युदासः क्वचित् प्रसज्यप्रतिषेधश्च यो वा भवतु सः निषेधः अनित्यः इति परिभाषायाः अर्थः। परिभाषायाः फलं भवति हे सुभ्रू इति रूपसिद्धिः। सुभ्रू शब्दस्य नेयङ्वङ्स्थानावस्त्री इत्यनेन नदीसंज्ञा प्रतिषिद्धा। नेयङ्वङ्स्थानावस्त्री इति सूत्रस्य अयमर्थः इयुङ्वङोः स्थितिः ययोस्तौ ईदूतौ नदीसंज्ञौ नस्तः न तु स्त्री इति। अतः सुभ्रूशब्दस्य हे सुभ्रूः इति रूपं भवति, किन्तु अनया परिभाषया नेयङ् इत्यादिना विधीयमानः यः निषेधः सः नदीसंज्ञा निषेधः सः अनित्यः इति बोध्यते। तथा च निषेधाभावेन नदीसंज्ञायां सम्बुद्धौ अम्बार्थनद्योर्ह्रस्वः इत्यनेन ह्रस्वे येङ्ह्रस्वात् सम्बुद्धेः इत्यनेन सम्बुद्धेः लोपे हे सुभ्रु इति रूपं सिद्ध्यति इति तेषाम् आशयः। एतावता पञ्चपरिभाषाः विवेचिताः वर्तन्ते, किन्तु पुरुतनानां प्रयोगान् दृष्ट्वा सूत्राक्षराणाम् एतादृशः अर्थः व्याख्यातृभिः कल्पितः। भाष्ये तु एताः पञ्चपरिभाषाः न विचारिताः वर्तन्ते, न सन्ति। तर्हि सौत्राक्षराणाम् अन्यथा नयनं कथम्? अतः भाष्य अनुक्त अन्यथा भाष्यानुक्तार्थः सौत्राक्षराणां न कल्पनीयः इति ग्रन्थकृत अभिप्रैति। सूत्रेषु क्वचित् तथा पदानि वर्तन्ते चेत् तेषाम् अदृष्टमेकमेव प्रयोजनं, भाष्यानुक्तार्थः अप्रमाणं भवति इति ग्रन्थकारस्य आशयः। किञ्च आनिलोडिति सूत्रे आड्ग्रहणस्य ज्ञापितेपि आङ्ग्रहणस्य ज्ञापितेपि स्वांशे चारितार्थ्यं तु न सम्भवति। यतः आगमशून्यः लोडन्तप्रयोगः आडागमशून्यः लोडन्तप्रयोगः न वर्तते।
माङिलुङ् इत्यर्थे माङ्योगे लुङ् विहितः, न माङ्योगे इत्यनेन माङ्योगे अडाटोः अभावः सम्भवति चेदपि लोल्लकारे आडागमशून्यस्य प्रयोगः न सम्भवति। अतः आड्ग्रहणं लोड्ग्रहणवदिति बोध्यम् इत्युक्तं। यतः लोड्ग्रहणमपि तत्र नापेक्षते, यतः नि इति स्वरूपं लोट् एव सम्भवति। अतः आगमशास्त्रमनित्यम् इति परिभाषा भाष्यकारैः न स्वीकृता इति ज्ञायते। किञ्च तथा भाष्यकारैः अनुक्तत्वादेव घोर्लोपो लेटिवा इति सूत्रे वाग्रहणं प्रत्याख्यातं भाष्यकारैः। घुसौण्यकस्य धातोः लेटि लोपो वा भवति इति सूत्रार्थः। स च भवन् अलोन्त्यस्य इति अन्त्यस्य भवति। दधत् दधात् इति उदाहरणद्वयं भवति। धाधातोः लेटि तिपि इतश्च लोपः परस्मैपदेषु इत्यनेन इकारस्य लोपे, शपि श्लौ द्वित्वे लेटोडाटौ इत्यनेन अटि घोर्लोपो लेटिवा इत्यनेन आकारस्य लोपे दध् अत् इति दधत् इति रूपं भवति। लोपाभावः भवति चेत् सवर्णदीर्घे दधात् इति रूपं। किन्तु दधा आत् इत्यवस्थायाम् अनेन सूत्रेण लोपेपि आगमशास्त्रस्य अनित्यत्वाभावेन आटि आकारश्रवणं सिद्ध्यते। आगमशास्त्रस्य अनित्यत्वे तु लोपे आटि असति दधात् इति रूपं न सिद्ध्यति। अटः अपि अभावे दधत् इत्यपि रूपं न सिद्ध्यति। तर्हि तद्रूपासिद्धौ वाग्रहणस्य आवश्यकत्वेन तस्य प्रत्याख्यानं कथं सङ्गच्छताम् इति विचारणीयम्। एवञ्च भाष्यकृत् अनभिमतत्वमेव अनेन विचारेण फलति। घोर्लोपो लेटिवा इति सूत्रे कैयटोपि भाष्यकारेण वाग्रहणं प्रत्याख्यातम् इत्युक्तं। केचित् तु अनित्यम् आगमशासनम् इत्यस्य ज्ञापकं वाग्रहणं वर्णयन्ति इति सः तत्र उक्तवान्। अनित्यत्वात् तस्य आटि असति दधादिति न स्यात्। अतः तत्सिद्धये क्रियमाणं वाग्रहणं परिभाषां ज्ञापयति इति तस्य आशयः। किन्तु इदं प्रयोजनं कथं वक्तुं शक्यं? यतोहि वाग्रहणे प्रत्याख्याते प्रत्याख्यातस्य तस्य ईदृशार्थकथनं कैयटस्य अयुक्तम् इति ग्रन्थकारस्य आशयः। अतः एताः परिभाषाः भाष्ये क्वापि न वर्तन्ते, वचनरूपेण न पठिताः। तेषां प्रयोगाणाम् एतत् परिभाषा साध्य प्रयोगाणां का गतिः इति चेत् तेषाम् अनुविधानमेव इति अग्रिमपाठे पठामः। किञ्च अत्रैव क्रमे आतिदेशकमनित्यं सर्वविधिभ्यो लोपविधिः इड्विधिश्च बलवान् इति द्वे परिभाषे इति व्याख्यातृभिः व्याख्याते वर्तेते। किन्तु एते अपि द्वे भाष्ये न दृष्टे, अतः अनयोः अपि प्रामाण्यं नास्ति। एवञ्च भाष्ये याः परिभाषाः न सन्ति तत्परिभाषासाध्यप्रयोजनानि कथं सिद्ध्यन्ति इति चेत् तेषाम् अनुविधानमेव इति अग्रे पठामः।